परिणताभ्यां प्राभवालम्बनाभ्यां प्रतिपदललिताभ्यां प्रत्यहं नूतनाभ्यां प्रतिमुहुरधिकाभ्यां प्रस्नुवल्लोचनाभ्यां प्रभवतु हृदये नः प्राणनाथ किशोरः। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरम्। नमः सर्वेभ्यः। षष्ठे अंके स्मः। इदानीम् उदयनः पद्मावतीम् अपि आहूतवान् अस्ति। सा तेन सह उपविष्टा अस्ति। महाराजस्य मनसि शङ्का अस्ति। शङ्का अथवा अपराधी भावः, गिल्टी। कं सन्देशं प्रेषितवान् स्यात्? किमर्थं मम कार्यमेव एवम् अस्ति। अहं प्रथमं महासेनस्य कन्याम् अपहृतवान्, विवाहं कृतवान्, किन्तु तां न रक्षितवान्। अनन्तरं राज्यमपि मम राज्यमपि नष्टवान्। एवं बहु कारणानि सन्ति। तथापि सः पितुस्थाने अस्ति। यथा पितुः पुत्रस्य विषये रोषः अस्ति, प्रायः तथा किमपि स्यात् इति पद्मावत्याः पुरतः स्वस्य हृदय वेदनाम् अथवा भावनां प्रकटयति। सा वदति, न किं शक्यं रक्षितुं प्राप्यकाले, तथा तत् किं वा कर्तुं शक्यते। There is no way to help anything whose hour of doom has come. प्रतिहारी तदा वदति, एषः काञ्चुकीयो धात्री च प्रतिहारम् उपस्थितौ, द्वारसमीपम् आगतौ इति, शीघ्रं प्रवेश्यताम्। सः तौ आगच्छतः ततः प्रविशति काञ्चुकीयो धात्री प्रतिहारी च। काञ्चुकीयः सः संस्कृतश्लोकेन एव सन्देशं प्रथमं श्रावयति। सम्बन्धि राज्यमिदमेत्य महान् प्रहर्षः, स्मृत्वा पुनर्नृपसुता निधनं विषादः, किं नाम दैव भवता न कृतं यदि स्यात्, राज्यं परैरपहृतं कुशलं च देव्याः। वसन्ततिलकावृत्ते अस्ति। सः प्रथमं वदति, ग्रेट इज मै जॉय on coming to this allied kingdom. allied kingdom इत्युक्ते सः कः? इदानीं महासेनस्य जामाता. but when I recall the loss of the princess, sorrow overtakes me. Then he says, oh fate, could you not have been content to have robbed him of his kingdom by enemies and spared the life of the queen? कथं तस्य मनसि राजकुमार्याः मृत्युवार्ता बहु तस्य मनसि अपि अत्यन्त शोककरी अस्ति इति। इदम् अत्र राज्यम् इदम् इति अत्र अस्ति। इदं सम्बन्धिराज्यम् एत्य महान् प्रहर्षः, पुनः नृपसुता निधनं स्मृत्वा महान् विषादः। हे दैव, परैः अपहृतं राज्यं देव्याः कुशलं च स्यात् यदि, तर्हि भवता किं नाम न कृतम्? पश्यामर्थं सम्बन्धिराज्यम् एत्य। सम्बन्धिराज्यम् इत्युक्ते एषः महासेनस्य जामाता अस्ति। भर्तुः जामातृराज्यं, भर्ता इत्युक्ते तेषां प्रभुः महासेनः, तस्य जामातृराज्यम् एत्य आगत्य मम इति सः कञ्चुकीयः वदति, मम महान् हर्षः, अधिकः प्रमोदः, अहम् अत्यन्त सन्तोषम् अनुभवामि, यतः भवान् अपि मम सम्बन्धी एव, मम
भर्तुः सम्बन्धी, अतः मम अपि सम्बन्धी, एवं महान् सन्तोषः एव अस्ति मम। किन्तु नृपसुता निधनम्, अस्माकं राजकुमारी वासवदत्ता या अस्ति तस्याः निधनवार्ता, सा मृता इति स्मृत्वा यदा पुनः पुनः तस्याः अनुपस्थिति इत्युक्ते सा यदा अस्मिन् लोके एव नास्ति इति यदा स्मरामि, विषादः मम मनसि बहु शोकः अथवा खेदः उत्पद्यते। हे दैव, दैव इत्युक्ते विधिं सा वदति, परैः अपहृतं, शत्रुभिः यत् राज्यं स्वायत्तीकृतं, दट् विच् दे टुक् ओवर्, देव्याः कुशलः। सो यु हैड टू ऑप्शन्स, वासवदत्तायाः कुशलः इत्युक्ते क्षेमः तदपि आसीत्, अथवा राज्यं यत् शत्रुभिः आक्रान्तमासीत् एवं तदासीत्, तेषु तयोः मध्ये भवेत् यदि, तर्हि भवता किं नाम क्षेमं न कृतम् इत्युक्ते अत्र राज्यं परैः अपहृतम् एकं, देव्याः कुशलम् एकं, तदा किं तदेव भवता न किं कृतं यदि एवं, इफ् यू वांटेड टू डू दिस यू कुड हैव chosen this anyway, you took over the kingdom, but you could have spared her life. देव्याः कुशलं यदि न कृतं स्यात्, it would have been, इत्युक्ते तस्य आशयः एवमस्ति, एवम् एकस्यानन्तरम् एकं विपत् आपतितं, तेषां मध्ये राज्यम् अपि नष्टं, उभावपि नष्टौ खलु, किमर्थं तथा अभवत् इति सः मनसि चिन्तयति। तदा प्रायः एवम् उक्त्वा तत्र धात्री अपि आसीत्, तया सह अथवा स्वगतं तत् किमपि अत्र न उच्यते। अनन्तरं काञ्चुकीयस्य रैभ्यस गोत्र इति एकत्र अस्ति, अग्रे वयं पश्यामः, रैभ्य इति तस्य नाम अपि अस्ति। प्रायः इदानीं कौशिक, भरद्वाज गोत्रनाम अपि भवति, कश्यप एवं नाम अपि तथैव भवति, प्रायः तथा स्यात् इति। एषा प्रतिहारी तदा आगत्य मार्गं दर्शयति, एषः भर्ता उपसर्पतु आर्यः, उपसर्पतु इत्युक्ते महाराजस्य समीपम् आगच्छतु। सः उपेत्य समीपम् आगत्य, जयत्वार्यपुत्रः, सः महाराजस्य जयघोषं करोति, धात्री अपि तथैव करोति, जयतु भर्ता। सबहुमानम् इत्युक्ते सः अत्यन्त किमपि आदरपूर्वकम्, आर्य, पृथिव्यां राजवंश्यानाम् उदयास्तमय प्रभुः अपि राजा सकुशली मया काङ्क्षित बान्धवः। पृथिव्यां राजवंश्यानाम् उदयास्तमय प्रभुः अपि राजा सकुशली मया काङ्क्षित बान्धवः. This api in the beginning of a sentence, usually that indicates a question. Api kushalam, we have learned that api is used for to and also, but usually in dialogues, even in otherwise vyavaharika sanskrite, यदा वयं परस्परं कुशलवार्तां पृच्छामः, भवान् कुशली, भवती कुशलिनी वा इति यदा पृच्छामः, तत्रैव अपि कुशलं तावदेव. These are all, we see lot of such very beautiful phrases in this drama. We can make a list of all these and start using them in our conversation. Api raja sakushali, saha pृच्छति, तत्पूर्वं कीदृशः राजा, he who on this earth has power to work the rise and fall of the royal houses, the king whose alliance I sought, is he well? So rise and fall of the royal houses इत्युक्ते अन्येषां सर्वेषां राजवंशीयानां
उदयः अस्तः तादृशः तस्य नाम उक्तवती चण्डमहासेन इति. Probably in those days he was a very powerful king. मनसि प्रश्नः भवति, तस्य पुत्रीं एषः अपहरणं कृत्वा विवाहं कृतवान्, सः किमपि न कृतवान् वा इति प्रश्नः भवति. किन्तु महासेनः अपि उदयनमेव जामातरम् इच्छति स्म. And probably all these it is left us as later all of you, those who are who can discuss upon this can do that. Because why he did not he could have attacked Udayana and he could have taken back Vasavadatta. So many questions arise, but सः तथा किमपि न कृतवान्. राजा तस्य विषये तु उदयनस्य प्रति सम्भाषणे वयं पश्यामः, अवन्ती राजपुत्री, प्रद्योतपुत्री, एवं तस्याः सम्बोधनम् अथवा तस्याः विषये यदा कदापि वदति. पितुः नाम श्रुत्वा जनकनन्दिनी इति यथा रामायणे अस्ति तथैव एषः अपि वदति. अतः एषः काञ्चुकीयं पृच्छति, पृथिव्याम् अस्मिन् भूलोके राजवंश्यानां क्षत्रियकुलोत्पन्नाः ये सन्ति तेषां सर्वेषां नृपाणाम् उदयास्तमय प्रभुः एषः कीदृशः अस्ति, तेषाम् उत्कर्षः, whether it is in prosperity or in their asta, if they lose their kingdom, that means it is in his hold, it's in his control. उदयास्तमय तादृश समर्थः, उत्कर्ष अपकर्षयोः क्षत्रियराजानां एषः समर्थः प्रभुः. अनन्तरम् एवं च मया काङ्क्षितबान्धवः, अहं काङ्क्षिता इत्युक्ते अभीष्ट इति. अभीष्ट in the sense he after having married Vasavadatta, he also has become very dear to Udayana. Maya काङ्क्षित बान्धवः, यः मया बन्धुत्वम् मम अभीष्टानुगुणं बन्धुत्वं यः स्वीकृतवान्, सः तादृशः लोकप्रसिद्धः राजा चण्डमहासेनः प्रद्योतः कुशली, स क्षेमः, क्षेमेण अस्ति वा कुशलं वा इति पृच्छति. Even to he could have just api raja sa kushali, but this is a beautiful way of asking, and that protocol, they have to follow all this. He has to, and such a great king he is talking about. अतः एतादृश पदैः पृच्छति. पृथिव्यां राजवंश्यानाम् उदयास्तमय प्रभुः अपि राजा स कुशली मया काङ्क्षित बान्धवः. अथ किं कुशली महासेनः इहापि सर्वगतं कुशलं पृच्छति. सः वदति सत्यम्. अतः किम् इत्युक्ते श्योर्, सर्टन्लि कुशली महासेनः इह अपि सर्वगतं कुशलं पृच्छति. सः कुशली अस्ति, तथैव सः अत्र सर्वेषां भवतां कुशलवार्तां सः पृच्छति इत्युक्ते सः कुतूहली अस्ति तद् ज्ञातुम्. तदा झटिति राजा आसनादुत्थाय, दिस् इस् एन् आक्षन्, he immediately to the moment he this we have seen usually in movies when they talk to a higher officer, though it is over the telephone, especially in the police department, or even when you are talking to some minister, immediately they stand up or they salute and talk. तथा एषः राजा अपि तथैव करोति. आसनादुत्थाय किम् आज्ञापयति महासेनः. तस्य मनसि तु पूर्वमेव बहु शङ्का अस्ति, भयम् अपि अस्ति, अपराधीभावः अपि अस्ति, एतत् सर्वं सम्मिश्रणम्. अतः किम् आज्ञापयति, वाट् आर् हिस् आर्डर्स्, किम् आज्ञां प्रेषितवान्, किम् आज्ञापयति इत्युक्ते तस्य सन्देशः कः इत्येव. सदृशमेतद् वैदेहीपुत्रस्य, काञ्चुकीयः
तस्य एतादृश शिष्टाचारं दृष्ट्वा सदृशम् एतत् वैदेही पुत्रस्य प्रायः सः उदयनस्य नाम वैदेही स्यात् अथवा सा विदेहा पुत्री आसीत्, विदेह प्रान्तस्य पुत्री। वैदेही पुत्रस्य विदेह जनानां राजा जनकः अपि बहु प्रसिद्धः, शिष्टाचारे सः अति प्रसिद्धः। सदृशम् एव एतत्, इट्स् वेरी बिफिटिंग, दिस् इस् वर्दी आफ् द सन् आफ् वैदेही आर् द पर्सन् हू हेल्स् फ्रम् विदेह राज्य। ननु आसनस्थेनैव भवता श्रोतव्यो महासेनस्य सन्देशः। ननु आसनस्थेन एव सन्धिः अस्ति। ननु ननु इत्युक्ते सर्टन्ली, आसनस्थेन एव भवता श्रोतव्यः महासेनस्य सन्देशः। This probably is Swagatam, or he just tells very worthy of his bringing up or his clan. Later he says, no, you need not stand up. आसनस्थेन एव, अत्र आसने उपविश्य एव महासेनस्य सन्देशं। यदा एषः आसनात् उत्तिष्ठति, अतः सः काञ्चुकीयः वदति, मास्तु मास्तु, उपविश्य एव महासेनस्य सन्देशं शृणोतु। पुनः उपविशति, यदा ज्ञापयति महासेनः उपविशति। काञ्चुकीयः वदति, एषः तस्य सन्देशः, दिष्ट्या परैरपहृतं राज्यं पुनः प्रत्यानीतम् इति। दिष्ट्या, लकीली आर् भाग्यवशात्, परैः अपहृतं, शत्रुभिः यत् आक्रान्तं राज्यं पुनः प्रत्यानीतं। पुनः प्रत्यानीतम् इत्युक्ते पुनः शत्रून् पराजित्य पुनः तत् प्राप्तम्। सः उदयनस्य प्रशंसां करोति, यतः नष्टराज्यः उदयनः, पुनः इदानीं प्राप्तराज्यः, एवं सर्वं कदाचित् भवति। किन्तु तत्र प्रमुखकारणं किं, यत् नष्टं भवति तस्य पुनः प्राप्तिः प्रधानं भवति। कातरा येऽप्यशक्ता वा नोत्साहस्तेषु जायते, प्रायेण हि नरेन्द्रश्रीः सोत्साहैरेव भुज्यते। सः एतत् तस्य प्रशंसावचनं, यत् राज्यं शत्रुभिः आक्रान्तमासीत् तत्तु पुनः प्राप्तवान् अस्ति। यतः इत्युक्ते तस्य कारणं किमर्थम् इत्युक्ते, कातरा येऽप्यशक्ता वा नोत्साहस्तेषु जायते, प्रायेण हि नरेन्द्रश्रीः सोत्साहैरेव भुज्यते। The timid and the weak are incapable of enterprise, and only the enterprising spirits enjoy, as a rule, kingly dignity. Narendra Shrihi. Kataraha, ye janaha, kataraha, katara is cowards. Ye bhiravaha, bhiru, katara, kapurusha, these are all samanarthaka pada for cowardly people. ये कातराः अपि अशक्ताः, ये कातराः अपि अशक्ताः, तेषु उत्साहः न जायते। प्रायेण नरेन्द्रश्रीः सोत्साहैः एव भुज्यते। he always is used to emphasize. सः वदति, भवान् नष्टराज्यं पुनः प्राप्तवान्, तत्र कारणं किं, भवतः उत्साहः। उत्साह is enthusiasm as well as hope. People who lose hope, they have no hope in life also. अतः कीदृशाः पुरुषाः, कातराः ये भीरवः अथवा अशक्ताः ये असमर्थाः, तेषु तादृशपुरुषेषु इत्युक्ते कातरेषु अशक्तेषु उत्साहः न जायते। तेषां
पुनः पुनः प्रयत्नं करणीयम् इति तादृश उत्साहः न भवति। प्रायेण इत्युक्ते बहुशः बहुधा नरेन्द्रश्रीः राज्यलक्ष्मीः सोत्साहिः ये उत्साहवन्तः उत्साहवतैः एव उत्साहवद्भिः एव भुज्यते इत्युक्ते राज्य राज्यभोगः अपि उत्साहवताम् एव येषाम् उत्साहः नास्ति तेषां राज्यं किं जीवितुमपि न शक्यते अतः इति अभिनन्दनं करोति काञ्चकीयः। एतत् महासेनस्य सन्देशः। अतः पुनः महाराजः एवं वदति आर्या सर्वमेतद् महासेनस्य प्रभावः। This can be Kanchuki or it can be the king's message also, because even Kanchuki is a learned person, not an ordinary this thing. So elderly person moreover. So he must have congratulated Udayana and he is telling Arya, Sarvametan Mahasenasya Sandhihi asti. Sarvametat, whatever I have achieved today, Idanim Maya Yat Kimapi Saditam, Tat Sarvam महासेनस्य प्रभावेण एव कुतः बिकास् अहम् अवजितः पूर्वं तावत् सुतैः सह लालितो दृढम् अपहृता कन्या भूयो मया न च रक्षिता निधनमपि च श्रुत्वा तस्यास्तथैव मयि स्वता ननु यदुचितान् वत्सान् प्राप्तुं नृपोऽत्र हि कारणम्। एतस्य तु पुनः पुनः यत् किमपि वार्ता भवतु यत् किमपि कोऽपि सन्देशः भवतु एतस्य मनः पुनः तस्यां दिशि एव धावति। अहम् अवजितः पूर्वं तावत् सुतैः सह लालितः दृढम् अपहृता कन्या भूयो मया न च रक्षिता निधनमपि च श्रुत्वा तस्यास्तथैव मयि स्वता ननु यदुचितान् वत्सान् प्राप्तुं नृपोऽत्र हि कारणम्। एषा हरिणी इति छन्दः। 17 अक्षराणि एव। 17 अक्षरेषु एव बहु सन्ति। मन्दाक्रान्ता अस्ति, शिखरिणी एषा, अनन्तरं हरिणी एवं the words just like the deer hops तथा भवति। एकैकस्य छन्दसः अथवा वृत्तस्य लक्षणं तस्य कथं तस्य प्रयोजनं तत्सर्वं तदेव महान् लोकः। तदेव यत् किं पठामः, छन्दशास्त्रं पठामः वा व्याकरणशास्त्रं पठामः वा, किन्तु एकं तु वक्तुम् इच्छामि, काव्ये सर्वं भवति, व्याकरणमपि भवति, यत्र वेदान्ततत्त्वानि भवन्ति तदपि किञ्चित् मध्ये भवति। अनन्तरं छन्दशास्त्रस्य तु परिचयः तु भवत्येव, भाषायाः ज्ञानमपि वर्धते। मम अभिप्रायेण काव्यपठनं काव्यास्वादनम् इट्स् अ होलिस्टिक् अप्रोच् इति मम अभिप्रायः। अस्तु, सः वदति when I was vanquished of yore he fondled me along with his sons। तस्य प्रथमम् अर्थं पठामि, अनन्तरम् एकैकपदस्य अर्थं वदामि। When I was vanquished of yore he fondled me along with his sons, then not only did I run away with his daughter, but I have failed to guard her. Now after hearing about her end he keeps for me still the same reward. Is it not then due to the king that I regain my proper kingdom? वत्सभूमि, वत्सान् इति अस्ति खलु, तथा एकैकमपि कारणं किमर्थं महाराजः एव कारणम् इति वदति। पूर्वं तावत् अहम् अवजितः, सुतैः सह लालितः, कन्या दृढम् अपहृता, एकैकं। पूर्वम् अहम् अवजितः, सुतैः सह, तावत् सुतैः सह लालितः, कन्या दृढम् अपहृता, भूयः, भूयो इस् नथिंग बट भूयः, मया
न रक्षिता च मध्ये योजयतु च भूयः मया न रक्षिता तस्याः निधनम् अपि श्रुत्वा मयि स्वता तथैव अस्ति इति प्रत्याहारः यू कैन जस्ट पुट दैट ननु उचितान् वत्सान् प्राप्तुम् अत्र नृपः हि कारणम् इट्स् अ क्वेश्चन पूर्वं प्रथमम् अहम् अवजितः पूर्वम् अहम् इत्युक्ते सः उदयनः अहम् अवजितः पराजितः तथापि यद्यपि किञ्चित् कथां स्मरतु पूर्वम् अवजितः इत्युक्ते इदानीन्तन वत्सदेशस्य नष्टवार्ता न पूर्वं महासेनः घोषवती किं किमपि यन्त्रनिर्मितं गजं तत्र वने तद् रचयित्वा तादृश उपायं रचयित्वा उदयनस्य बन्धनं कारितवान् आसीत् ततः पूर्वमपि अवजितः अनन्तरं सः किम् अवमाननं कृतवान् वा न सः अत्यन्त आदरेण तं कारागृहे न स्थापितवान् तावत् सुतैः सह लालितः मां तस्य पुत्रः गोपालकः तथा पालकः चण्डमहासेनस्य तथैव इत्युक्ते पुत्रवात्सल्येन अहं लालितः तत्रैव तस्मिन् राजभवने एव एकत्र एषः अपि स्थापितः he for a king that is an insult but he does not see it that way but I was not insulted by him with all he was treating me as his own son as long as I was in their kingdom and then only he had sent Vasavadatta to learn Veena so that was happening सुतैः सह लालितः ते यथा सुतः अहमपि एकः सुतः इव अहं पालितः अनन्तरं मया कन्या दृढम् अपहृता कन्या इत्युक्ते राजकुमारी वासवदत्ता दृढम् इत्युक्ते बलात् बलात् इत्युक्ते सः स्वयं कन्यादानं न कृतवान् अहमेव अपहरणं कृतवान् अनन्तरं किं कृतवान् अपहृत्य कन्याम् अपहृत्य रक्षणं कृतवान् वा न मया च न रक्षिता तस्याः पुनः तस्याः रक्षणकार्यमपि पत्युः यत् कर्तव्यमस्ति तत्रापि अहं विफलः जातः पुनः तस्योपरि अन्यत् किम् अभवत् तस्याः निधनं श्रुत्वा इदानीं पुत्र्याः मरणवार्तां श्रुत्वा तथापि मयि स्वता एतादृश एकैकमपि किमपि अप्रियवार्ता एव तथापि एतत् श्रुत्वापि मयि स्वता इत्युक्ते आत्मीयता अस्ति एतस्य अनन्तरमपि मम विषये आत्मीयता अस्ति ननु इत्युक्ते निश्चयेन उचितान् वत्सान् प्राप्तुम् इदानीम् उचितान् वत्सान् इत्युक्ते यत् मम भाग्ये आसीत् मम योग्य इत्युक्ते अहं वत्सराजस्य योग्यराजः तादृश उचितान् वत्सान् the country that will be in बहुवचन वत्सान् इत्युक्ते सामन्तराज्यान् सर्वान् प्राप्तुं नृपः अत्र कारणं हि एषः चण्डमहासेनः एव प्रमुखकारणं तं विना मया किमपि कर्तुं न शक्यते स्म इति एतस्य राज्यप्राप्तेः सफलतां तस्य कारणम् इति वदति अनन्तरं काञ्चकीयः चिन्तयति एषः तु काञ्चकीयः चिन्तयति भासमहाकविः he doesn't want to continue the same dialogue for a long time whether it is grief about Vasavadatta or Udayana's some remembrance
or it can be Padmavati, Vasavadatas, whichever character that will not be that will not go for a long time. Suddenly there will be a different topic. एष महासेनस्य सन्देशः कञ्चुकीयः वदति अस्तु अहं तु उदयनस्य महासेनस्य प्रद्योतस्य सन्देशं श्रावितवान् देव्याः सन्देशः अपि अस्ति बिकास् धात्री इस् वेटिङ्ग् टु टेल् दट् इह अत्र भवती कथयिष्यति एषा धात्री वसुन्धरा तस्याः सन्देशं कथयिष्यति तत्क्षणमेव एषः अङ्गारवतीं स्मरति हा अम्बा षोडशान्तः पुरज्येष्ठा पुण्या नगरदेवता मम प्रवासदुःखार्ता माता कुशलिनी ननु इदानीं तस्य कुशलवार्तां तु पृष्टवान् इदानीम् अङ्गारवत्याः कुशलवार्तां पृच्छति षोडशान्तः पुरज्येष्ठा पुण्या नगरदेवता मम प्रवासदुःखार्ता माता कुशलिनी ननु one who is senior among 16 queens, the holy goddess of the city Ujjaini, my mother, who was afflicted by grief at our departure, is she well? Shodashantah Purajyeshta, probably Pradyotasya Shodasha Patnyah Asan, Teshu Esha Eva Jeshta Pramukha पट्टमहिषी च षोडशान्तः पुरज्येष्ठा पुण्या अन्तःपुरे एषा एव प्रधाना पुण्या इत्युक्ते अत्यन्त गौरवान्विता अथवा प्रातस्मरणीया नगरदेवता नगराधिष्ठात्री एषा नगरस्य भाग्यश्रीः इव भाग्यलक्ष्मीः इव एषा अस्ति मम प्रवासदुःखार्ता प्रवासदुःखार्थ यदा अहं तस्याः कन्याम् अपहृत्य मम देशम् आगतवान् प्रायः कियत् दुःखम् अनुभूता स्यात् सा तादृशी माता मम मातृस्वरूपिणी कुशलिनी ननु सा कुशलिनी अस्ति वा सा इदानीं भीतशोका अस्ति वा अस्ति खलु इति पृच्छति धात्री वदति अरोगा भट्टिनी भर्तारं सर्वगतं कुशलं पृच्छति अत्र अस्मिन् नाटके बहु किम् एकैक पात्रस्यापि Pradyota and Angaravati, they do not appear on the stage, but still everybody is very good, but so many things happen in one way that is very special in this Nataka. Otherwise, they would have brought a message with some very ironical, this thing, taunting, insulting Udayana. They could have Pradyota or Angaravati. Definitely, they had all rights to do that. But this shows whatever happens, great people. They leave it to the fate and they move on. They don't keep on brooding over the same thing, talking about that, accusing, all that. So even that is a message here. And moreover, that Vasavadatta's this thing was not Udayana's mistake. He did not intentionally do. So many things have happened which are not in our control. When such is the case, to maintain the relations that have been the relations that have old relations, if people keep on putting blaming each other, and that won't serve the purpose. Moreover, the relations will be spoiled. So in that way, both Pradyota and Angaravati, they are great. अरोगा भट्टिनी अरोगा इत्युक्ते सा अत्यंत अनामया इत्युक्ते स्वस्था अस्ति अरोगा भट्टिनी भट्टिनी इस् यूजुअली द प्रधान महिषी इत्युक्ते सा अत्यंत आरोग्य संपन्ना अस्ति अस्माकं राजमहिषी कुशलम् अस्ति सा कुशलिनी अस्ति
भर्तारं सर्वगतं कुशलं पृच्छति. भर्तारम् इत्युक्ते भर्ता इदानीम् उदयनः सर्वगतं कुशलं. सर्वगतं कुशलम् इत्युक्ते अत्र यत् या वार्ता तत्रापि सर्वैः श्रुता, अतः इदानीं ओवराल् कुशलं पृच्छति. अत्र सर्वं कुशलं वा इति पृच्छति. सवदत्तायाः वियोगं कथम् अनुभूयते, अथवा इदानीं द्वितीयविवाहं कृतवान्, इदानीं कुशली अस्ति वा, दट् ఈస్ लेफ्ट् अवर् इमेजिन्. सर्वगतं कुशलं पृच्छति. सर्वगतं कुशलम् इति अम्बा ईदृशं कुशलं. सः पुनः एवं चिन्तयति, कथं सर्वं कुशलमेव, पश्यतु ईदृशं कुशलं, लुक् एट् मी, दिस् इस् मै प्लैट्, ऐ एम् वेरि वेल्, आल् इस् फैन्. एवम् इत्युक्ते सः दुःखितः, तथापि एवं वदति. म इदानीं भर्त्रातिमात्रं सन्तप्तुं करोमि, परिष्कारं करोमि. भर्त्रा अत्र एवं त्र भवेत्. मा इदानीं, मे इदानीम् इत्युक्ते मा इदानीं भर्त्रा अतिमात्रं सन्तप्तुं. यदा एषः वदति उदयनः, अम्बा ईदृशं कुशलम् इति, लुक् एट् मी, यस् एव्रिथिङ्ग् आल् इस् फैन् इति यदा वदति, सा धात्री तं सान्त्वयति. एनफ् नौ आफ् द एक्सेसिव् सारो मै लार्ड्. मा इदानीं भर्त्रा अतिमात्रं सन्तप्तुं. किमर्थं पुनः शोकसागरे निमज्जति, अतः पर्याप्तं, तथा मास्तु इति वदति. धारयत्वार्यपुत्रः उपरतापि अनुपरता. उपरतापि अनुपरता महासेनपुत्री एवम् अनुकम्प्यमानार्यपुत्रेण. धारयतु आर्यपुत्रः. धारयतु इत्युक्ते हाव् करेज्, कंट्रोल योर्सेल्फ. उपरता अपि अनुपरता. उपरता इत्युक्ते डेड्. उपरता अपि, दो वासवदत्ता इस् डेड्. अनुपरता, शी इस् नाट् डेड्, बिकास् महासेनपत्री उपरता अपि अनुपरता एवम् अनुकम्प्यमाना आर्यपुत्रेण. Because the king loves her so much, and even after even after a long time, he's still remembering her and feeling so bad, and as if it's her his sorrow is so fresh that as if she is dead now. तथा एषः पुनः पुनः तस्याः स्मरणं कृत्वा पुनः एवं रोदिति सन्तापम् अनुभवति खलु. अतः धन्या सा वासवदत्ता, या पूर्वं सा हि दग्धाप्यदग्धा इति एकत्र आसीत्. अतः उपरतापि अनुपरता. सा यद्यपि मृता, तथापि तस्याः स्मरणेन अथवा तस्याः कीर्तिशरीरम् इदानीमपि जीवितम् अस्ति, या पुनः उदयनेन स्मर्यमाणा अस्ति. अथवा कः कं शक्तो रक्षितुं मृत्युकाले रज्जुच्छेदे के घटं धारयन्ति, एवं लोकस्तुल्यधर्मो वनानां काले काले छिद्यते रुह्यते च. एषः अपि अत्यन्त तत्त्वं जानाति, जीवनस्य वास्तविक कटु सत्यमपि जानाति. कः कं शक्तो रक्षितुं मृत्युकाले रज्जुच्छेदे के घटं धारयन्ति, एवं लोकस्तुल्यधर्मो वनानां काले काले छिद्यते रुह्यते च. अर्थं पठामि. Who can arrest the hand of death when the victim's hour has come? कः कं शक्तः रक्षितुं मृत्युकाले. Should the rope now break asunder, who can save the pitcher? This refers to the thick rope tied to the neck of a pitcher and used for drawing water from a well. And if the rope snaps, even the pitcher falls into the well, and it's a challenge to retrieve that. So it's very difficult. Evam
The same law holds for men and trees. And in season they in season they perish, and in season they spring. एका उपमा तु रज्जुच्छेदे घटं कः के धारयन्ति इति, अन्यं तु एवं वृक्षस्य उपमा अस्ति. अस्तु, मृत्युकाले कः कं रक्षितुं शक्तः? मृत्युकाले कः कं रक्षितुं शक्तः? रज्जुच्छेदे घटं के धारयन्ति? एवं लोकः वनानां तुल्यधर्मः, काले छिद्यते च काले रुह्यते. मृत्युकाले मरणावस्थायां कः जनः कम् अन्यं कं रक्षितुं रक्षणं कर्तुं समर्थः भवति. इत्युक्ते यस्य मृत्युकालः सन्निहितः अस्ति, किम् अन्यः कोऽपि तस्य मरणं विनिमयं कर्तुं शक्यते वा? न, तथा न शक्यते. अतः यदा मृत्युकालः सन्निहितः अस्ति, तस्य रक्षणं केनापि कर्तुं न शक्यते. तस्य उदाहरणम् उपमा अथवा दृष्टान्तं रज्जुच्छेदे घटं के धारयन्ति. यदा तत् रज्जु इत्युक्ते दट् रोप्, छेदे when it snaps, घटं के धारयन्ति. घटम् इत्युक्ते कलशम्. I told that example. When it has snapped, and who can hold that? It's so difficult. Okay, you just imagine that scene. It's impossible. न असाध्यम्. एवम् इत्युक्ते एवं रीत्या लोकः वनानां तुल्यधर्मः. लोकः इत्युक्ते जनाः, वनानां, वन इत्युक्ते अत्र वृक्षाः, वृक्षाणां तुल्यधर्मः. उभयोः वृक्षाणां तथा जनानां समानधर्मः, समानस्वभावः भवति. काले छिद्यते च काले रुह्यते. काले इत्युक्ते समये समये वृक्षाणां वृक्षच्छेदनं भवति, अथवा वृक्षे they renew their foliage. Not everything, it will be bare, the tree. पुनः तत् सर्वं वसन्त ऋतौ सर्वं पल्लवः, पत्राणि, पुष्पाणि, फलानि सर्वं भवति. इत्युक्ते अत्र जीवनेपि चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्तिः इति यत् योगन्धरायणः उक्तवान्, एवमेव जीवने तथा वने many even in many subhashitas, this thing has been, the simile has been with the trees. Probably the growth pattern and every tree is unique. तथैव एकैक पुरुषः अपि भिन्नः एव. अनन्तरं परोपकारविषयेपि वृक्षाणां स्वयम् आतपे स्थित्वा छायां यच्छन्ति, फलानि यच्छन्ति परोपकारार्थम् इति. सत्पुरुषाणां तोलनं वृक्षाः परोपकारार्थं फलन्ति वृक्षाः इति अस्ति. they stand erect like good people. अतः भवान् अपि सत्पुरुषः वृक्षः इव. जीवने कष्टमपि भवति, सुखमपि भवति. तत् वृक्षं पश्यतु, यथा तत्रापि वृक्षस्यापि तादृशी अवस्था भवति, पुनः तत् सर्वं रोहति पुनः वृक्षः. एवमेव अतः अत्यन्त दीनावस्थां मा कुरु, धारयतु आत्मानम् इति. Then the king says, Raja, मा एवं, not that, not so sir. इत्युक्ते पूर्वं यदा विदूषकः अपि अलं सन्तापेन, अत्यधिकसन्तापेन अलम् इति यदा उक्तवान्, तदा किम् उक्तवान्? घोषवत्याः प्राप्तेः अनन्तरं यत् सप्रेस्ड्, यः सन्तापः अन्तः हृदये आसीत्, तदिदानीं जागृतः अभवत् इति वदति. अत्रापि कारणं वदति. स्थगयामः अत्र. What is the meaning of Vasava? Vasava is Indra.
Vasavadatta is given by Vasava. See, just because all the words have meaning in Sanskrita, we cannot, for everything, we need not tell that. Probably she might have been uh, uh, born by the blessings of Indra. That is also possibility is there. But we need not dissect each and every word. Udayana, Vasavadatta, the characters have meaning. But here Vasavadatta, probably she might have been a gift of Lord Indra. Even otherwise, a good name they must have kept. मम विश्वविद्यालयपरीक्षा जून् 10 समापयिष्यति। किमहं ततः पश्चात् प्राजेक्ट् सब्मिट् करवाणि? जून् 10 दिनाङ्के वा? I think enough time has been given. Probably अद्य कः दिनाङ्कः? 12. 20 days. एकवारं सन्देशं प्रेषयतु. Please send a message. Meaning of ruhyate. Ruhyate is the passive karmani prayoga pada of rohati. Rohati is to grow. That karmani I told, that's the style of Samskrita bhasha. Ataha the trees grow, vrikshaha rohanti, vrikshaihi ruhyate. Tata. Legalities in Swapna Vasavadatta is mentioned. Can you please explain? अस्तु वदामि। अहम् एकं कार्यं करोमि, पुनः पृष्ट्वा वाट्साप् ग्रूप् मध्ये सन्देशं प्रेषयामि, नो चेत् अग्रिमकक्षायां वदामि, सूचयिष्यामि। अस्तु वा? तद्विषये प्राजेक्ट् विषये अधिकचिन्ता मास्तु। छात्राणां क्रेडिट्स् अस्ति, अहं जानामि। दिस् अप्लैस् टु mainly students who have because these are all these have credits, these courses. अतः प्रायः तेषां तद्विषये अधिक चिन्ता अथवा आसक्तिः। अस्तु, चिन्ता मास्तु, तद्विषये अहं पृष्ट्वा सूचयामि समयावकाशविषये। टेक्निकालिटीस् इन् द सेन्स् स्वप्नवासवदत्ता नाटकम् एकम्, इट्स् अ पर्फेक्ट् प्ले, यू कैन कॉल इट एज अ प्ले पर्फेक्ट। Now you have to think in a way that if you have to, for some time, you have to become directors of a movie or a drama. So what do you call as a play perfect? How it should be, how should be the story, and how the dialogue delivery, the role, पात्राणि, एवम् अस्मिन् विषये किञ्चित् चिन्तयित्वा लिखन्तु इति आशयः। पश्यामः। पूर्णिमा। Namo Namaha Mohoday. When Udayana said that Purvam Tavat Aham Avajitaha, means Parajitaha, when he was Parajitaha earlier, that I didn't understand. प्रथमदिने अहं कथाम् उक्तवती भगिनी। Udayana had actually, as he knew Udayana plays Veena well and he tames the wild elephants, he had made a machine like artificial elephant looking like a creature where soldiers were hidden inside, and they captured Udayana as he was playing the lute or Veena. He was captured by Pradyota soldiers. He was imprisoned, and later Pradyota doesn't want to put him in the prison. I had told the story. So that incident he is telling. He is okay. And you said that Aham Avajitaha, which Vritta you said containing 17 letters? Akshara. Harini. ಧನ್ಯವಾದ. स्वागतम्. मीता. नमस्ते महोदय. नमस्ते.
how much time would have elapsed between Vasvadatta's passing away and his marriage to Padmavati? Because it seems that the messenger has come from Mahasena after Hmm. both the incidents have happened. So I'm just wondering, was there a very Uh, short time between the marriage? अस्तु भगिनी, अहं भवतीमेव एतं प्रश्नं पृच्छामि. How much do you want? No, Just from no, the no. My question is, I'm not sarcastic, भगिनी. कृपया तथा न चिन्तयतु. no, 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 Vati. Many, there are many such instances Hmm. which are left to our imagination, isn't it? That's what There I is wanted to no, just discuss, So, how because much do you want? How much do you expect? no, in my Because, mind, just because I'm thinking that there was no messenger after Vasadatta's death from Mahasena who had come. very good observation, Bhagini. That is what I'm telling. Hmm. How much must have lapsed because he got back his kingdom. Meanwhile, Right. Vasadatta is with Padmavati, and then he needs some time to approach this Magadha Raja Darshaka to build the army. Though Yogandarayana is also helping that. He has Hmm. he has disappeared from the scene. This is a see. First is this has two parallelly going themes. One is political, the other is that romantic theme. So both are happening simultaneously. It is a two-layered story that's happening. So on one side, Yogandarayana is planning his best to get back the kingdom. Hmm. At the same time, Vasavadatta is safe in Padmavati. So many things are there. So, how much time do you expect? You tell me. Hmm. First, ma'am, just one question I want to ask. How much time would it have taken for a messenger to come from Mahasena to Vatsadesh? Just geographically, if we were to think of that. No, they are not very far apart. But Hmm. you can just think like this. Pradyota is very well aware of uh, Udayana losing the kingdom. And he Hmm. also knows about the death of Vasavadatta. Now, as he has got back his kingdom, he has sent the messenger. You will know why that Datri also has come. That also some curiosity you keep it. Okay. Okay. And then he has sent the messenger mainly to congratulate Udayana now. Okay. So, whatever time you want, if you want 6 months, you can keep it as 6 months. Let us not go for years. That is too Hmm. long. So, No, he that is has too long. regained the kingdom, and Hmm. Pradyota, he has never expressed any hatred or any such hard feelings towards Udayana. Hmm. Assuming, I am telling all these are assumptions. So he is very happy and he loved as his own son Done. that Yeah. earlier we had seen. But he So didn't he send any messenger for consolation when Vasudhatta passed away. That's what I'm thinking. maybe Or he had sent Bhagini, but we do not know. okay, because both the things, it seems like have so happened many that so many somebody. questions arise, Right, but right. uh, no, oh, Just no as a problem. We can healthy just discussion, I was just thinking. Jai Ram Mahodaya. नमस्ते आचार्ये। Namaste. मम अद्य अस्माभिः एकं वाक्यं दृष्टं। अहम् इदानीं पठामि। मा इदानीं भर्त्रा अतिमात्रं सन्तप्तुम् इति। तत्र तुमुन् प्रत्ययः अस्ति, किन्तु संतापेन इति एतत् वाक्यं शुद्धमेव अस्ति वा? मा इदानीं
भर्त्रा अतिमात्रं सन्तप्तुम् इति इत्येव अस्ति तत्र क्रियापदं न अस्ति खलु अत्र मा इत्युक्ते मास्तु इति अर्थे भवति अस्तु मा सन्तप्तुं तथा मास्तु इति अतः शुद्धः एव अस्तु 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 It is a bit strange. तुमुन् केवलं तुमुन् एव अस्ति अस्मिन् वाक्ये अस्तु अस्तु धन्यवादः राममहादेवन् नमस्ते महोदय नमस्ते किम् अस्ति महोदय इदानीं मम आनन्दः बहु रज्जुच्छेदे के घटं धारयन्ति इति उदाहरणं बहु उचितम् सत्यम् अतिसुन्दरमपि अस्ति किमित्युक्ते people draw water from wells, you know, even 10,000 years ago, also the same practice, and use a rope and a ghatam. And Yes. when the rope is weak and it fails, the ghatam falls into the well. Yes. And the person who draws the water can do nothing about it. He may be a great person, very balashali and everything, and maybe the most intelligent man or weakest person also, but he can do nothing about it. So he cannot blame himself for the pot falling into the well. And just before this, Raja was saying that he was feeling very sad about Narakshita. Vasavadatta Maya Narakshita iti vadati. So this is an answer to that saying, if you are drawing water from a well and the rope breaks and the ghatam falls into the well, you cannot blame the person who is drawing the water. Just like that, you cannot blame yourself. That is what the first part is consolation, second part is hope. So first also comparison पुनरपि अन्यत् चिन्तनं मम rajju and ghatam, they are very famous examples in Vedanta. पूर्वं रज्जु सर्प आसीत् अद्य अत्र तु घटम् अस्ति. So I think he has covered Vedanta more or less. Anna Mahodaya, अन्यदेकं वक्तुम् इच्छामि. We are reading this for the first time in the sense here first reading. As you keep reading, maybe second, third reading these kavyas, every time you read it, you get a new insight into that. That is the beauty of these kavyas. We would not have paid much attention to certain lines. Second time or third time when you read, each and every this thing appears. Oh, what philosophical this thing Kanchukiya gives, or clever this thing, like that. Tatha bhavati. Satyam. Vasanatake बहु सत्यम. And that is what I had read some time back. I myself see different age. This thing also, age also matters. Our maturity, and when we read other works, so many things matter. First reading doesn't make any great impact or appeal. But as I am teaching now, I am enjoying it myself. Earlier, when I had read, I had not enjoyed it as I am doing now. Now, each and moreover, I am paying attention to the language usage. Very small, very, very short these things, but yet very powerful. तथा अस्ति. भाषायाः विषये स्वीकरोतु अथवा किमपि वैचारिक प्रबुद्धता आर् नाटकस्य very very nowhere that loosening this thing is there, loose ends, very beautiful तथैव. And भवादृशाः विमर्शकाः यदा पृच्छन्ति तदापि नूतन किं नाटकस्य नूतन विषयाः स्फुरन्ति. सत्यं महोदय. अस्तु शारदा भगिनी. स्वता इति पदस्य अर्थः कः?
स्वतः इत्युक्ते बिकमिंग वेरी क्लोज, आत्मीयता. Oneself, that means Pradyota has considered Udayana as a person who belongs to himself, like his own sons. Okay. ಧನ್ಯವಾದ. About the assignment, definitely I'll get back to you. Riti Bagini Preshayati Sandesham. Just like the Decca elephant, I learned about the Trojan horse. The same kind of trick was used to defeat a king. And the city of Troy was overcome by the assailant, hiding in the belly of the giant horse. An interesting plan of action in ancient Greece and India. Great minds certainly think alike. Satyam Bhagini. Tatha eva. So many things we try to compare, or so many things, light on so many practices of those days. Tatha bhavati. Astu samapayamah. Sarve bhavantu sukhinah, sarve santu niramayaः, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. Dhanyavadaः. Shubharatriः. अग्रिम सोमवासरे पुनर्मिलामः. कृपया प्रायः सन्देशः प्रेषितम् अस्ति अथवा प्रेष्यते. परश्वः कक्षा नास्ति. अग्रिम सोमवासरे पुनर्मिलामः. शुभरात्रिः.